विश्वेश्वराय नरकान्तक तारणाय कर्णामृताय शशिशेखर कर धारणाय कर जटाधराय दारिद्र्यदुखदहनाय नमः शिवाय गौरीप्रियाय रजनीशकला राय कालान्तकाय भुजगादिपकङ्कणाय गङ्गाधराय गजराजविमर्दनाय दारिद्र्यदुर्गदहनाय नमः शिवाय भक्तप्रियाय भवभयापहाय उग्राय दुःख भवसागरतारणाय ष्मयाय गुणनाम सुलुत्यकाया दारिद्र्यदुःखदहनाय नमः शिवाय चर्माम्बराय शवस्म विलेपनाय फालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जटाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चाननाय फणिराज विभूष णाय एमांशुकाय भुवनत्रय मण्डिताय आनन्दभूमिवरदाय तमोपतमाय दारिद्र्यदुर्गदहनाय नमः भानुप्रियाय भवसागरधारणाय कालान्तकाय कमलासनपूजिताय नेत्र नेत्रत्रयाय शुभलक्षणलक्षिताय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रगुणाधवरप्रदाय या ना प्रि नरकाता पुण्यु पुण्य भरीताय दहनाय दारिद्र्युखनाय शिवाय पुण्यु पुण्य भरार्चिताय मुद्दीश्वराय पलटा गणेश गीतप्रियाय वृषभेश्वरवाहनाय मातङ्गचर्मवसनाय महेश्वरायतारितदुःखदहनाय नमस्ति वाय वसिष्ठेन कृतं स्तोत्रम् सर्वरोगनिवारणं सर्वसम्पत्करं शीघ्रं पुत्रपौत्राभिवर्धितं पुत्रपौत्रादिवर्धनं त्रिसन्ध्यं यः पटे नित्यं स हि स्वर्गमवाप्नुयात् ॐ नमः शिवाय